भक्तचित्तरञ्जनं सदैव नन्दनन्दनं सुपिच्छगुच्छमस्तकं सुनादवेणुहस्तकम् अनङ्गरङ्गसागरं नमामि कृष्णनागरं नमामि कृष्णनागरम् प्रतिपद्यते निर्विघ्ने अस्विष्णो नाशे विष्णोराविशतां पदं घ्राणेनांशेन गन्धस्य प्रतिपत्तिर्यतो भवेत् निर्विघ्ने अक्षिणीत्वष्टा लोकपालो विशद्विद्भो चक्षुषांशेन रूपाणां प्रतिपत्तिर्यतो भवेत् निर्विघ्नायस्य चर्माणि लोकपालो नीलो विशत प्राणेनांशेन स्पर्शं येनासो प्रतिपद्यते कर्णावस्य विनिधर्नो घृणस्य स्वं विविशूर्दिश श्रोत्रेणांशेन शब्दस्य सिद्धिर्येन प्रपद्यते कुण्डलं सुचारुगन्धमण्डलं प्रजाङ्गनैकवल्लभं नमामि कृष्णदुर्लभं यशोदया समोदया सगोपया सनन्दया युतं सुखैकदायकं नमामि गोपनायकं नमामि गोपनायकम् सदैव पादपङ्कजं मदीयमानसे निजं दधानमुत्तमालकं नमामि नन्दबालकं समस्तदोषशोषणं समस्तलोकपोषणं मनसांशेन येन सो विक्रियां प्रतिपद्यते आत्मानं चास्य निर्भिन्नं ब्रह्मीमानो विशत्तपदम् कर्मणासेन येन सो कर्तव्यं प्रतिपद्यते सत्त्वं चास्य निर्भिन्नं महान्धेश्वराविशत् चित्तेनांशेन येन सो विज्ञानं प्रतिपद्यते श्रीकृष्णो यस्य तारकं यशोमती किशोरकं नमामि चित्तचोरकं दगन्तकान्तभङ्गिनं सदा सदा रसङ्गिनं दिने दिने नवं